ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। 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 ॐ श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी त्रिजग्निकुण्डसम्भूता देवकारसमुद्धता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपासाद्य क्रोधाङ्काराङ्कुशोज्ज्वला मनोरूपेषु कोदण्ड पञ्चतन्मातृसायक निजारूपप्रभापूर्ण ब्रह्माण्डमण्डल चम्पकाशोकपुन्नाग सौगन्धिकलसत्कच कुरुविन्दमणिश्रेणी कणकोटीरमण्डिता अष्टमीचन्द्रविभ्राज देवस्तलसोविद मुखचन्द्रफलङ्काव मुर्गनामविशेषकः वदनस्वरमाङ्गल्य गृहतोरणचिल्लिका वस्त्रलक्ष्मी परिवाह जलमीनाभलोचन नवचम्पकपुष्पाव नासाताण्डविराजित ताराकान्तितिरस्कारे नासाभरणवासर कदम्बमञ्जरी तृप्त कर्णपूरमनोहर ताटङ्कयुगलीभूत सपुरोडुपमण्डल पद्मरागशिलादस्य परिभाविकपोलभू नवविक्रमबिम्बश्री निकारी जन्मचर शुद्धविद्याङ्कुराङ्कार द्विजपञ्चिद्वयोज्ज्वल कर्पूरबीजकामोद समाकर्षदिगन्धर निजासल्लपमाधुर्य विधिपश्चित्प्रक्षिपि मन्दस्मितप्रभापूर मज्जित्कामी समानस अनाकलितसादृश्य विमुखश्रीविराजित कामी समर्थमाङ्गल्य सूत्रशोभितकन्धर कनकाङ्गदकेयूर कमनीयभुजान्वित रत्नग्रैवय चिन्ताकलोलमुक्तफलान्वित कामेश्वरप्रेमरत्न मणिप्रतिमणिस्तनि नाभ्यालवालरोमाली तथा फलकुजक्रियं लक्ष्यलोमरदादाराज सुमन्यमञ्जम स्तनभारदलन्मज्ज पणबन्धवलिप्रिया अरुणारुण कौसुम्ब वस्त्रधास्तुकटीकटी रत्नकिङ्किणिकारण्य रसनाधाम्भूषित कामेशज्ञान सौभाग्य माताभोदुपयामित माणिक्याकुटाकार जानुद्वयविराजित इन्द्रगोप्त परिक्षिप्त स्तनतोरणजङ्गिक गूढगुल्प पूर्वपृष्ठ दीष्ट प्रपरान्वित नखदीर्णि सञ्चण्ड नमज्जन्नतमोगुण पदद्वे प्रभाजाल पराकृतसरोरुह सिञ्जानमणिमञ्जीर मण्डित श्रीपदाम्बुज मराली मन्दगमन महालावण्य श्रीमतिः सर्वारुणनमध्याङ्गी सर्वाभरणभूषा शिवकामेश्वरङ्कास्थ शिव साध्विनमल्लभ त्रिवेणुसङ्गमध्यस्थ श्रीमन्नगरनायक चिन्तामणि गृहन्तस्थ पञ्चब्रह्मासनस्थ महापद्माकविसंस्थ कदम्बवनवासिनी सुधासागरमध्यस्थ कामाक्षी कामरूपिणी देवश्रीगणसङ्गात स्तूयमानात्मवैभव भण्डासुरवधोपुत्र सिद्धिसेन समन्वित सम्पत्करी सनारूढ सिन्दूरव्रजसेवित अश्वरूढातिशिताश्व कोटिकोटिपिरावृत चक्रराज गदारूढ सर्वायुधपरिष्कृत गेचक्रदारूढ मन्त्रिणी परसेवित गिरिचक्रदारूढ दण्डनादपुरस्कृत ज्वालामालिनदाक्षिप्त वह्निप्राकारमध्यग भण्डसैन्यवधोदुक्त सिद्धिविक्रमहर्षित नित्यापराक्रमाटोप निरीक्षण समुष्कृत भण्डपुत्रवधोदुक्त बालविक्रमनन्दित मन्त्रिण्यम्म विरिक्त भुजङ्गवधोषित विस्तृतप्राणहरण वाराही वीरनन्दित कामेश्वरं कालोक कल्पना श्रीगणेश्वर महागणेश निर्भग्न विघ्न यन्त्र परिहर्षित भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यक्षवर्षिणि कराङ्गुलि न नारायण दिशापतिः महापाशुपदग्नि निद्रासुरसैनिक कामेश्वराग्नि निद्राब्द समण्डासुरभूमिक ब्रह्मोपैत्रनेत्रादि देवसंस्कृतवैभव हरनेत्रं नितन्दग्ध कामसञ्जीवनौषधिः श्रीमद्भागवतकोटेक स्वरूपमुखपङ्कज कटलकटिपर्यन्त मध्यकोटस्वरूपिणि सिद्धिकोटेकतापन्न कट्टिसौभागचारिणि मूलामन्त्रात्मिक मूलकोटत्रैकलेबर कुलामृतैक रसिक कुलसङ्केतन पालनि कुलाङ्गाण कुलन्तस्थ कौलिनि कुलयोगिनि अकुल समयान्तस्थ समयाचरतत्पर मूलाधारेक निलय ब्रह्मग्रन्थिवेदिनि मणिपूरान्तरदुषित विष्णुग्रन्थिवेदिनि आज्ञाचक्रान्तरालस्थ रुद्रग्रन्थिवेदिनि सहस्राम्बुजारूढ सुधासारविवर्तिनि कटिलता समृषि चक्रोपरिसंस्थिता महाशक्तिकुण्डलिनि दिशसन्तनीति भवानी भावनागम्य भवारण्यसुपडारिका भद्रप्रिया भद्रमूर्ति भक्तिशोभाभ्यदायिनी भक्तिप्रिया भक्तिगम्य।